हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्ष्यायाः 41तमं दिनम्। अग्रे उदः स्था स्तम्भोः पूर्वस्य this is little different sutram compared to all other sutrams. Different in the way the pattern is little different here. So अत्र मया पूर्वम् उक्तम् अत्र आदेशविधानम् एकवारं स्मृत्वा आगच्छन्तु इति। प्रायशः भवन्तः आदेशविधानं पठित्वा तत् स्मरन्ति इति अहं मत्वा अहम् अग्रे चरामि। अत्र उदः स्था स्तम्भोः पूर्वस्य तत्र त्रीणि पदानि उदः स्था स्तम्भोः पूर्वस्य। पुनः अनुस्वारस्य इ परसवर्णः इत्यस्मात् सवर्णः इति अनुवर्तते। उदः इति पञ्चमी एकवचनान्तं रूपं, स्था स्तम्भोः षष्ठी द्विवचनान्तं रूपं, पूर्वस्य षष्ठी एकवचनान्तं रूपम्। एतद् विधिसूत्रम् उदः स्था स्तम्भोः पूर्वस्य सवर्णः इति सम्पूर्णं सूत्रं भवति। इदानीं पदशः वयम् अर्थं पठामः, ज्ञास्यामः। अत्र उदः इत्यत्र पञ्चमी एकवचनान्तं रूपम् अस्ति। अतः तस्मात् इति उत्तरस्य एतत् परिभाषासूत्रम् अत्र प्रवर्तते। तेन यत्र पञ्चमी निर्देशः भवति तेन स्थानिनः पूर्वं विद्यमानं किञ्चन रूपं सूचयति इति अर्थः। अतः कथम् अत्र अर्थः स्वीकरणीयः? उदः इत्तन्नाम उद् उपसर्गात् परम् इति स्वीकरणीयम्। अतः स्थानिनः पूर्वमस्ति इति सूचयितुं तत्र पञ्चमी निर्देशः। अतः यदि वाक्यं वयं लिखामः उद् उपसर्गात् परम् इति भवति। तत्र उद् इति बाटम् स्ट्रोक् इस् मिस्सिङ्ग् हियर्। अस्तु, अग्रे स्था स्तम्भोः इत्यत्र स्था शब्दस्य तथा स्तम्भशब्दस्य तत्र षष्ठी द्विवचनान्तं रूपं। षष्ठी स्थाने योग इत्यनेन अनिर्धारितषष्ठी तत्र स्थानिनं सूचयति। अतः स्थानि अत्र स्था शब्दः तथा स्तम्भशब्दः अत्र स्थानि भवति। स्थानिनः पूर्वम् उद् इति उपसर्गः भवेत् इति अत्र सूत्रार्थः। तथा भवति चेत् किं भवति? पूर्वस्य अत्र पूर्वस्य नाम what's the reference when you say पूर्वम् and परम्? It's always with reference to that स्थानि। अतः पूर्वस्य नाम स्थानिनः पूर्वतन वर्णसदृशस्य इति अर्थः। अतः पूर्वस्य सवर्णः इति स्वीकरणीयम्। अत्र परसवर्णः इतिवत् पूर्वस्य सवर्णः इति स्वीकुर्मश्चेत् तस्य अर्थः स्थानिनः पूर्वतन वर्णसदृशस्य इति अर्थः। अत्र स्मरणार्थं वयम् अग्रे पश्यामः। अत्र अवगम्यते इति मन्ये। कः अर्थः? उद् इति उपसर्गः भवेत्, ततः परं स्था शब्दः वा स्तम्भशब्दः वा भवति चेत् तदानीं स्था शब्दस्थाने अथवा स्तम्भशब्दस्थाने च तस्मात् पूर्वं विद्यमानस्य वर्णस्य सदृशः वर्णः तत्र आदेशः भवति इति अर्थः। अतः स्था शब्दस्थाने पूर्ववर्णादेशः भवति, स्तम्भशब्दस्थाने पूर्ववर्णादेशः भवति इति ज्ञातम्। अत्र तस्मात् इति उत्तरस्य इत्यनेन उदः इत्यत्र पूर्वनिमित्तत्वं भवति। पुनः स्था शब्दस्य स्थाने पूर्ववर्णसदृशादेशः भवति इति वदामः चेत् तत्र पुनः प्रश्नः भवति। अत्रैव मया उक्तम् एतन्निमित्तम् उक्तं तत्र एकवारम् आदेशविधानं पठित्वा आगच्छन्तु इति। अत्र आदेशविधाने क्वचित् सम्पूर्णस्य आदेशः भवति, क्वचित् अन्त्यवर्णस्य आदेशः भवति, क्वचित् आदिवर्णस्य आदेशः भवति। कुत्र एषा समस्या कुत्र भवति चेत् यत्र अनेक वर्णात्मकः
स्थानी भवति तत्रैव इयं समस्या भवति उदाहरणम् अत्र स्था इति स्वीकुर्मः चेत् सकारः थकारः आकारः स्तम्भ इति स्वीकुर्मः चेत् सकारः मकारः भकारः अकारः एवं अनेक वर्णात्मकः स्थानी अत्र वर्तते स्था इत्यत्र अनेके वर्णाः सन्ति तत्र एकः वर्णः तत्र आदेशः अत्र पूर्वतनवर्णसदृशस्य एकस्य वर्णस्य आदेशः तत्र आदेशत्वं तत्र भवति इति वदामश्चेत् तत्र सकारस्य स्थाने भवति वा तकारस्य स्थाने वा आकारस्य स्थाने वा अथवा सम्पूर्णस्था शब्दस्य आदेशः वा अथवा आदिवर्णस्य सकारस्य वा अन्तिमवर्णस्य आकारस्य वा इति प्रश्नः भवति अतः यदि भवन्तः तद् आदेशविधानं स्मरन्ति तत्र एतत् सूत्रं पठितवन्तः आदेः परस्य इत्येतत् सूत्रम् अत्र किम् उच्यते यत्र यत्र पूर्वनिमित्तम् उक्त्वा ततः परम् अयम् आदेशः भवति इति उच्यते तत्र सर्वत्र आदिवर्णस्य एव आदेशः भवति इति अस्य सूत्रस्य अर्थः अत्र पश्यन्ति किम् उच्यते उद् इति उपसर्गः तस्मात् परं स्था शब्दः वा तस्मात् परं स्तम्भशब्दः भवति तत्र कश्चन आदेशः भवति इति उच्यते अतः उद् इति पूर्वनिमित्तमस्ति तस्मात् परं स्था शब्दः तस्मात् परं स्तम्भशब्दः एवं तत्र परस्य बोधः तत्र वर्तते यत्र यत्र एतादृश परस्य बोधः भवति तत्र पररूपस्य आदिवर्णस्य आदेशः भवति उदाहरणम् उद् प्लस् स्था भवति चेत् तत्र उद् उपसर्गात् परम् इति उच्यते अतः परस्य इति परबोधः अस्ति इति कारणेन परशब्दरूपं किम् अस्ति स्था अस्ति तस्य शब्दरूपस्य आदिवर्णस्य स्थाने आदेशः भवति इति ज्ञेयम् अतः इफ् यू गेट् द सिचुएशन लाइक उत् प्लस इट्स नॉट लकार उत् प्लस स्था और स्तंभ इट्स अनेक वर्ण स्थानी अस्ति तत्र परबोधः वर्तते उत् इत्यस्मात् परं स्था अस्ति अतः पररूपस्य आदिवर्णस्य स्थाने अत्र पूर्वसवर्णादेशः भवति इति सूत्रस्य अर्थः अवगम्यते इति मन्ये so hope you are able to follow it so whatever adesha that comes in this situation that happens at the place of sakara it will not replace entire word or it will not placed at the end of the word as we used to do normally. Okay, hope this is clear. Any questions here just in the adesha vidhana? Then we'll see how the purva savarna comes there, which purva savarna comes there, that we'll see later. Any questions at this point? श्रूयते अत्र उत् उपसर्गात् अन्तिमवर्णः तकारः अस्ति तदेव पूर्वसवर्णः वा न तत् त्यजतु अत्र आदेः परस्य अर्थः अवगम्यते वा तन्नाम आदेः परस्य अवगच्छामि सकारः सकारात् परं यः तकारः अस्ति तस्य परसवर्णः सकारस्य स्थाने आगच्छति वा न कः वर्णः आगच्छति तद् भिन्नम् इदानीं मास्तु परन्तु कुत्र भवति एतत् स्पष्टं खलु सकारस्य स्थाने भवति तत् सकारः तावत् पर्याप्तम् अतः सकारस्य स्थाने कश्चन आदेशः भवति परन्तु सः कः आदेशः इति वयम् अग्रे पश्यामः अस्तु नमस्ते महोदय नमस्ते अत्र उत् स्था योजनेन सकारस्य स्थाने भवति आदेशः भवति परन्तु इति चोर्लि इत्यस्य अपवादो वा लकार किमर्थम् उपरि लिखितम् न अत्र दोषः अत्र मया न परिष्कृतम् अत्र स्थास्तम्भोः इति लेखनीयम् आसीत् अस्तु धन्यवादः I copied from Torli Sutram the slide, so that could have been the reason. Hari Om. Mahodaya, utti द्वादश उपसर्गाणाम् इति उक्ति एकम् उपसर्गः आम् तत्र विशेषरूपं नास्ति किल विशेषरूपम् इति उपसर्गः एव निपातः एव अत्र
अस्तु आदेः परस्य इति सूत्रेण स्था इति या स्तम्भ इति पदयोः प्रारम्भाक्षरं प्रारम्भवर्णं सकारं नास्ति सकारस्य स्थाने इति वयम् आदेशं किं चित्वा अत्र स्थापयामः तद्वा तद्वयम् अग्रे पश्यामः परन्तु सकारस्य स्थाने आदेशः भवति इति ज्ञातव्यम् आदेः परस्य सूत्रे आधारे आम् आम् आदेः परस्य इत्यनेन सकारस्य स्थाने आदेशः भवति इति ज्ञेयम् आरम्भवर्णे प्रथमवर्णे आम् आम् अस्तु अनन्तरम् अत्र उदः इति उद् उपसर्गात् परम् इति लिखितं वस्तुतः तत्र उपसर्गः एव न तत्र निपातः इति स्वीकरणीयम् उद् निपातात् परम् इति स्वीकुर्वन्ति यतः उपसर्गाः क्रियायोगे एव उपसर्गाः भवन्ति अन्यत्र निपाताः एव भवन्ति अतः सूत्रे उपसर्गः इति न उच्यते अतः निपातः अपि भवितुम् अर्हति अस्तु इदानीम् अग्रे चरामः इदानीम् एतावत्पर्यन्तम् अस्यां स्थितौ सकारस्य स्थाने कश्चन आदेशः भवति इति ज्ञातम् इदानीं कः आदेशः भवति इति चिन्तयामश्चेत् किम् उच्यते पूर्वस्य सवर्णः तत्र आदेशः भवति तन्नाम अत्र पूर्ववर्णः कः अस्ति अत्र एकं स्मर्तव्यं परवर्ण इत्युक्ते यथा पूर्वं तोर्लि इत्यत्र परसवर्णादेशं कृतवन्तः परन्तु अत्र पूर्वसवर्णादेशः इति उच्यते तन्नाम स्थानिनः पूर्वं यः वर्णः अस्ति तस्य सवर्णः तत्र आदेशः भवति इति अर्थः अत्र स्था इति स्वीकुर्मश्चेत् अत्र उत् प्लस् स्था इति स्थितिः तत्र स्था इत्यस्मात् पूर्वं यः वर्णः अस्ति तकारः तस्य सवर्णः एव सकारस्य स्थाने आदेशः भवति अत्र अस्माभिः बहुवारं प्रायशः एतादृशं पठितं स्यात् स्था इत्यत्र तकारस्य अत्र स्था इत्यत्र विद्यमानस्य वर्गद्वितीयस्य तकारस्य सवर्णः सकारस्य स्थाने भवति इति तथा नास्ति तथा भवति तत् पूर्वसवर्णः अपि नास्ति परसवर्णः अपि नास्ति अत्र स्पष्टम् उच्यते पूर्वसवर्णः इति तेन स्था इत्यस्य स्थानिनः पूर्वं यः वर्णः अस्ति तस्य वर्णस्य सवर्णः तत्र आदेशः सकारस्य स्थाने भवति इदानीं स्था इत्यस्मात् पूर्वं तकारः अस्ति अतः तथा अत्र अस्मिन् सूत्रे तकारः एव भवति सर्वत्र स्था पूर्वं यतः उदः इति उक्तं ततः दकारः एव भवति अतः दकारस्य सवर्णाः के के सन्ति तकारः थकारः दकारः धकारः पुनः नकारः पञ्चवर्णाः सन्ति सवर्णाः परन्तु अत्र सकारः अनुनासिकवर्णः नास्ति अतः यदा वयम् आदेशं वयं स्वीकुर्मः तत्र अनुनासिकवर्णानाम् अनुनासिकः निरनुनासिकवर्णानां निरनुनासिकः इति स्वीकुर्मः यथा दकारस्य निरनुनासिकः लकारः नकारस्य अनुनासिकः लकारः इत्येवं तोर्लिसूत्रे वयं स्वीकृतवन्तः तत्र अत्र सकारः निरनुनासिकः अतः निरनुनासिकः वर्णः एव तत्र सवर्णः भवितुम् अर्हति अतः तकारः वा तकारः वा दकारः वा धकारः वा तत्र भवितुम् अर्हति इदानीम् एतेषु वर्णेषु कः वर्णः तत्र आदेशः भवितुम् अर्हति इति पृच्छामश्चेत् तत्र तुल्यास्य प्रयत्नम् इति सूत्रं पठितवन्तः तत्र किम् उच्यते यत्र वर्णोच्चारणस्थानं समानं भवति यत्र प्रयत्नः समानः भवति तादृशः एव वर्णः तत्र आदेशः भवति अत्र सवर्णः भवति सः अत्र आदेशः भवति इति अस्माभिः पठितम् अत्र स्थानं स्वीकुर्मः अत्र तुल्यास्य प्रयत्नम् अत्र आस्य शब्देन स्थानं सूच्यते अतः सकारः दन्त्यः भवति सकारः दन्त्यः पुनः तकारः थकारः दकारः धकारः एते वर्णाः अपि दन्त्याः एव स्थानं समानं वर्तते सा अन्यत् किम् उच्यते तुल्यास्य प्रयत्नशब्देन किम् उच्यते अस्माभिः पूर्वं
आभ्यन्तरप्रयत्नः स्वीकृतः। तत्र सकारस्य आभ्यन्तरप्रयत्नः कः, तथा तवर्गीयवर्णस्य आभ्यन्तरप्रयत्नः कः इति एकवारं पश्यन्तु। अत्र तवर्गीयस्य स्पृष्टः प्रयत्नः, सकारस्य ईषत् विवृतः प्रयत्नः। अत्र प्रयत्नः समानः नास्ति। अत्र तवर्गे यद्यपि 4 वर्णाः सन्ति, तेषां सर्वेषामपि स्पृष्टः प्रयत्नः समानः, स्पृष्टः प्रयत्नः तेषां, सकारस्य तु ईषद्विवृतः प्रयत्नः। इदानीमपि तत्र समानता दृश्यते, तवर्गवर्णानां समानता दृश्यते। अत्र तवर्गः तकारस्य यः धर्मः अस्ति सः एव धर्मः तकारस्य अपि अस्ति। अधुना अपि तत्र समस्या एव, सकारस्य स्थाने कः वर्णः आदेशः भवति। यदि आभ्यन्तरप्रयत्नं स्वीकुर्मः चेत् तत्र तवर्गवर्णाः सर्वे अपि स्पृष्टाः, सकारः ईषत् विवृतः, तर्हि कः वर्णः तत्र आदेशः भवितुम् अर्हति न जानीमः। अतः एतावत् पर्यन्तम् अस्माभिः यत्र यत्र तुल्यास्य प्रयत्नम् इत्यनेन यत्र यत्र तुल्यवर्णं वयं स्वीकृतवन्तः, तत्र सर्वत्र प्रयत्नस्य साम्यं दृष्ट्वा तदनुगुणं वयं स्वीकृतवन्तः। परन्तु अत्र एव उदः स्था स्तम्भोः पूर्वस्य इत्यत्र एव किञ्चित् वैशिष्ट्यं भवति। किम् इति चेत् अत्र आभ्यन्तरप्रयत्नः अपि समानः इति कारणेन अत्र एव वयं पुनः बाह्यप्रयत्नमपि वयं पश्यामः। अत्र सकारस्य बाह्यप्रयत्नः कः अस्ति, पुनः तवर्गीयवर्णानां बाह्यप्रयत्नः कः अस्ति, वयम् एकवारं पश्यामः। स्मरन्ति वा सकारस्य बाह्यप्रयत्नः कः, तथा तवर्गीयवर्णानां बाह्यप्रयत्नाः के भवन्ति इति स्मरन्ति वा? स्मरन्ति चेत् चाट् मध्ये प्रेषयितुं शक्नुवन्ति। अस्तु, अहमेव दर्शयामि तर्हि। अत्र एतत् स्मरन्ति इति मन्ये। अत्र वर्गीयव्यञ्जनेषु वर्गप्रथमाः अल्पप्राणाः भवन्ति, वर्गद्वितीयाः महाप्राणाः, वर्गतृतीयाः अल्पप्राणाः, वर्गचतुर्थाः महाप्राणाः, वर्गपञ्चमाः अल्पप्राणाः, तथा शकार शकार सकाराः महाप्राणाः, यकार वकार लकार रकाराः अल्पप्राणाः, हकारः महाप्राणः। पुनः तत्र वर्गप्रथमस्य वर्गद्वितीयस्य शकार शकार सकाराणां च विवार श्वास अघोषाः बाह्यप्रयत्नाः, तथा वर्गतृतीय चतुर्थ पंचम यवरलरः वर्णानां संवारनादघोषाः बाह्यप्रयत्नाः। इदानीं पश्यन्तु, तवर्गीयवर्णाः के सन्ति। इदानीं तकारः थकारः दकारः धकारः। तेषु वर्णेषु तल्तुल्यः प्राणः तत्तुल्यः विवारश्वासघोषः। अत्र तकार तकारयोः तथा सकारस्य च समानः दृश्यते। विवारः तथा श्वासः अघोषः इति समानः दृश्यते। तत्र पुनः थकारस्य महाप्राणः, पुनः सकारस्य अपि महाप्राणः। अतः तथ दध इत्येतेषु थकारः तुल्यः दृश्यते सकारेण। अवगम्यते इति मन्ये। अत्र 4 वर्णाः तकारः थकारः दकारः धकारः। तेषु वर्णेषु महाप्राणः वर्णः थकारः, तथा धकारः, तथा सकारः। तेषु पुनः विवारश्वास अघोषानुगुणं धकारः सकारः द्वयोः साम्यं तत्र तुल्यता दृश्यते। अतः सकारस्य सवर्णः धकारः, धकारस्य सवर्णः सकारः। अवगम्यते इति मन्ये। यदि वयम् आभ्यन्तरप्रयत्नं स्वीकुर्मः चेत् तत्र तथा नैव सम्भवति। तत्र तवर्गीयाः स्पृष्टाः, सकारः ईषद् विवृतः, अतः तत्र साम्यं नैव शक्यते। अतः एव अत्र बाह्यप्रयत्नं स्वीकृत्य तत्र साम्यं दृश्यते। तत्र सकारस्य तुल्यः वर्णः धकारः भवति। तथा स्वीकुर्मः चेत् अत्र यत्र उत् उपसर्गात् निपातात् परं स्था शब्दः वा स्तम्भशब्दः भवति, तदानीं सकारस्य स्थाने धकारः एव आदेशः भवति इति निर्णीयते। सावगम्यते इति मन्ये। इदानीं
लघु उदाहरणमेकं दृष्ट्वा ततः परं प्रश्नोत्तरं पश्यामः। अत्र उद् प्लस् स्था इति स्थितिः, तत्र पदान्तजष्ट्वं भवति, अतः उद् प्लस् स्था पुनः तदेव रूपं। ततः परं चर्त्वं भवति, अत्र संहिता अस्ति इति कारणेन खरिच इत्यनेन नित्यचर्त्वं भवति, तेन उत् स्था इति स्थितिः। तस्मात् परं पुरः उदः स्था स्तम्भोः पूर्वस्य इत्यनेन पूर्वसवर्णे कृते सकारस्य स्थाने थकारादेशः भवति। अत्र एतादृशः भ्रमः न कर्तव्यः। अत्र सकारस्य स्थाने ततः परं विद्यमानस्य थकारस्य आदेशः भवति इति न चिन्तनीयम्। अत्र थकारः द्विवारम् आगतम् इति कारणेन पूर्ववर्णस्य एव सवर्णः तत्र आगतः इति न चिन्तनीयम्। वस्तुतः पूर्वसवर्णः इत्यनेन उदः उत् इत्यत्र विद्यमानस्य तकारस्य एव सवर्णः सकारस्य स्थाने आगतः, अतः उत् प्लस् तकारः थकारः आकारः। इदानीं पुनः उत्था इति रूपं, पुनः तत्र उत्थानं तथा रूपाणि अन्यानि रूपाणि भवन्ति अग्रे। इदानीं स्तम्भ इति पश्यामः चेत् उत् प्लस् स्तम्भ, तत्र पुनः खरिच इत्यनेन चर्त्वम् उत् स्तम्भ, पुनः सकारस्य स्थाने थकारः, अत्रापि उत् थकारः तम्ब, पुनः उत्तम्भ, क्षम्यताम् अत्र थकारः लेखनीयः, सो यू शुड हैव बीन रिटन सिमिलर टू दिस। उत् उकारः तकारः थकारः थकारः, एवं तत्र क्रमेण लेखनीयमस्ति, क्षम्यताम्। अत्र उत्तम्भ इति रूपं भवति, अतः उत्तम्भनम् एवं प्रयोगः सिद्ध्यन्ति। अस्तु, अत्र प्रश्नः अस्ति वा किम्? पूर्वसवर्णः उड् योगः स्तः, अत्र सकारस्य स्थाने आदेशः भवति। सकारात् पूर्वं यः उपसर्गः अस्ति तस्य पूर्व सकारात् पूर्वं यः वर्णः अस्ति तद् उपसर्गात् अन्तिमवर्णः तकारः अस्ति, तस्य एव ग्रहणं भवति इति अर्थः वा? आम् आम्, स्पष्टं महोदय, धन्यवादः। अस्तु, अतः एव पूर्वसवर्णः इति उच्यते। सद्यतन संक्षेपः। विरामावसानम् इत्यनेन अवसानसंज्ञां पठितवन्तः। यत्र यत्र अनुच्चारणं भवति तत्र विरामः भवति, विरामस्य अपरं नाम अवसानं। पुनः वावसाने इत्यनेन विरामे परे चरादेशः झल्वर्णानां भवति, झर्वर्णानां भवति इति दृष्टं। पुनः तोर्लि इत्यत्र परसवर्णादेशः भवति, तथा उदः स्था स्तम्भोः पूर्वस्य इत्यनेन पूर्वसवर्णादेशः भवति इत्यपि वयं पठितवन्तः। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।